सीतया स्थितं लङ्कागतो दृष्ट्वा युद्धाय दैवतैश्च समागम्य द्रष्टुमभ्यागतोरणो राम राम महाबाहो शृणु गुह्यं तनहतनो समरे विजयिष्यसि। शत्रुविना जपे नित्यम् अक्षय्यं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमम् रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वकरं भुवनेश्वरं सर्वदेवात्मको एषा तेजस्वी रश्मिभावनः देवासुरगणान् लोकान् पादिगपस्थिभिः एष ब्रह्मा च विष्णुश्च शिवस्कन्द प्रजापतिः महेन्द्रो धनकः यमः सोमो ह्यपाम्पतिः पितरो वसवस्याय हस्तिनो मरुतो मनुः वायुर्वह्निः प्रजाप्राणो प्रभाकरः आदित्यः सविता सूर्यः खगः सुवर्णसदृशो भानुः हिरण्यरेता दिवाकरः हरिजश्च सहस्रार्थी सप्त सप्तिर्मरीचिमान् तिमिरोन्मदनः शम्भुस्त्वं मार्ताण्डकंशुमान् हिरण्यगर्भशिशुर्नो भरविः अग्निगर्भोदित्यः पुत्रः शङ्खश्विकीर्णाशनः व्योमनादस्थमो भेदी ऋग्यजुस्सामपारगः वृष्टिरपां मित्रो विद्यवीधि प्लवङ्गमः आतपे मण्डले मृत्युः पिङ्गलः सर्वदापनः विश्वो महातेजा रक्तः सर्वभवोद्भवः नक्षत्रगः ताराणामधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते। नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जय भद्राय हर्यस्वाय नमो नमः नमो नमः सहस्रांसो आदित्याय नमो नमः नमः उग्राय वीराय सारङ्गाय नमो नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्य आदित्य वर्षसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नाय मितात्मने धन्नाय देवाय ज्योतिषां पतये नमः तप्तजामीकराभाय वहनये नमस्तमोऽभिनिघ्नाय ऋषये लोकसाक्षिणे नाशयत्येष वैभूतं तदेव सृजति प्रभुः यत्येष तपत्येष वर्षत्येष तपस्येष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणा वेदाच्च कथवच्चैव कदूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एष रविः प्रभुः येन मापत्सु गुच्छेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन्नावसीदति राघव पूजयस्वैनमेकाग्रो देवदेवं जगत्पतिम् एतत् त्रिगुणितं जप्त्वा युद्धेषु विजयिष्यसि। अस्मिन् क्षणे महाबाहो रावणं तं वदिष्यसि। एवमुक्त्वा तथा एतत्त्वा महातेजा नष्टशोको भवत्तदा धारयामास सुप्रीतो राघवः प्रयता आदित्यं प्रेषजप्ता तु परं हर्षमवाप्तमान् सुदीर्घोत्वा धनुरादाय वीर्यवान् रावणं प्रेष्ठरुष्टात्मा युद्धाय समुपागमत् सर्वयत्नेन महता वधे तस्य अधरवदनिरीक्ष रामं मुदितमना परमं प्रसुर्ष्यमाणः जरपति संशयं विदित्वा सुरणमज्जगतो। संशयं।